श्री एकादशमुखी हनुमत्कवचम्। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणा नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा
मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य 11मुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुरानन भाषितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक 11वक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः।
वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40,000 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दनऋषिः स्मृतः प्रसन्नात्मा हनूमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य
दर्पः पातु चोदरं ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य 11 इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैक 11 वक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति
विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40,000 पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य 11मुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच
नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दनऋषिः स्मृतः प्रसन्नात्मा हनूमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा क्रोडास्यः पातु मां नित्य मैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि
तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरम्। सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठेत् सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं
पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 सहस्राणि पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणा नाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य 11मुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैक 11वक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्
दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40,000 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य एकादशमुखात्मनः इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दनऋषिः स्मृतः प्रसन्नात्मा हनूमाश्च देवता परिकीर्तिता छन्दोनुष्टुप् बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत् ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः
वंबीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। रामबीजो राक्षसेन्द्रस्य दर्पः पातु चोदरम्। ह्रसंबीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीम्बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रम्बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठे सदा। एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं। पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं। स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40,000 पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः। यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य। संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं। यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य 11मुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं। ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभाषितं। कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता।
छन्दोनुष्टुप् बीजं वायुसुतस्तथा मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः क्रौं बीजात्मानयनयोः पातु मां वानरेश्वरः शं बीजरूपः कर्णौ मे सीताशोकविनाशनः ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः सुग्रीवसचिवः पातु जानुनी मे मनोजवः पादौ पादतले पातु द्रोणाचलधरो हरिः आपादमस्तकं पातु रामदूतो महाबलः पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत् दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक् ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया दयां कुरु मयि प्राणनाथ वेदितुमुत्सहे कवचं वायुपुत्रस्य 11 इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं
वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुरानन भाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दन ऋषिः स्मृतः। प्रसन्नात्मा हनुमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद् गोप्यं वै कीर्तितं मया। रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम्। एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते। 40 सहस्राणि पठेच्छुद्धात्मको नरः। एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान्। द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात्। क्रमादेकादशादेव मावर्तनजपासुधीः। वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः।
यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः। ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महात्। इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः। लोपामुद्रा उवाच कुम्भोद्भवदया सिन्धो श्रुतं हनुमतः परं यन्त्रमन्त्रादिकं सर्वं त्वन्मुखोदीरितं मया। दयां कुरु मयि प्राणा नाथ वेदितुमुत्सहे। कवचं वायुपुत्रस्य एकादशमुखात्मनः। इत्येवं वचनं श्रुत्वा प्रियायाः प्रश्रयान्वितं वक्तुं प्रचक्रमे तत्र लोपामुद्रां प्रति प्रभुः। अगस्त्य उवाच नमस्कृत्वा रामदूतां हनुमन्तं महामतिं ब्रह्मप्रोक्तं तु कवचं शृणु सुन्दरि सादरं। सनन्दनाय सुमहत् चतुराननभाषितं कवचं कामदं दिव्यं रक्षः कुलनिबर्हणं। सर्वसम्पत्प्रदं पुण्यं मर्त्यानां मधुरस्वरे। ॐ अस्य श्रीकवचस्यैक एकादशवक्त्रस्य धीमतः हनुमत्स्तुतिमन्त्रस्य सनन्दनऋषिः स्मृतः। प्रसन्नात्मा हनूमाश्च देवता परिकीर्तिता। छन्दोनुष्टुप् समाख्यातं बीजं वायुसुतस्तथा। मुख्यः प्राणः शक्तिरिति विनियोगः प्रकीर्तितः। सर्वकामार्थसिद्ध्यर्थं जप एव मुदीरयेत्। ॐ स्फ्रें बीजं शक्तिधृक् पातु शिरो मे पवनात्मजः। क्रौं बीजात्मा नयनयोः पातु मां वानरेश्वरः। शं बीजरूपः कर्णौ मे सीताशोकविनाशनः। ग्लौं बीजवाच्यो नासां मे लक्ष्मणप्राणदायकः। वं बीजार्थश्च कण्ठं मे पातु चाक्षयकारकः। ऐं बीजवाच्यो हृदयं पातु मे कपिनायकः। वं बीजकीर्तितः पातु बाहू मे चाञ्जनीसुतः। ह्रां बीजो राक्षसेन्द्रस्य दर्पः पातु चोदरं। ह्रसं बीजमयो मध्यं पातु लङ्काविदाहकः। ह्रीं बीजधरः पातु गुह्यं देवेन्द्रवन्दितः। रं बीजात्मा सदा पातु चोरुवार्धिलङ्घनः। सुग्रीवसचिवः पातु जानुनी मे मनोजवः। पादौ पादतले पातु द्रोणाचलधरो हरिः। आपादमस्तकं पातु रामदूतो महाबलः। पूर्वे वानरवक्त्रो माग्नेय्यां क्षत्रियान्तकृत्। दक्षिणे नारसिंहस्तु नैऋत्यां गणनायकः। वारुण्यां दिशि मामव्यात् खगवक्त्रो हरीश्वरः। वायव्यां भैरवमुखः कौबीर्यां पातु मां सदा। क्रोडास्यः पातु मां नित्यमैशान्यां रुद्ररूपधृक्। ऊर्ध्वं हयाननः पातु गुह्याधः सुमुखस्तथा। रामास्यः पातु सर्वत्र सौम्यरूपो महाभुजः। इत्येवं रामदूतस्य कवचं यः पठे सदा एकादशमुखस्यैतद्
गोप्यं वै कीर्तितं मया रक्षोघ्नं कामदं सौम्यं सर्वसम्पद्विधायकं पुत्रदं धनदं चोग्र शत्रुसङ्घविमर्दनं स्वर्गापवर्गदं दिव्यं चिन्तितार्थप्रदं शुभम् एतत् कवचमज्ञात्वा मन्त्रसिद्धिर्न जायते 40 पठेच्छुद्धात्मको नरः एकवारं पठेन्नित्यं कवचं सिद्धिदं पुमान् द्विवारं वा त्रिवारं वा पठन्नायुष्यमाप्नुयात् क्रमादेकादशादेव मावर्तनजपासुधीः वर्षान्ते दर्शनं साक्षात् लभते नात्र संशयः यं यं चिन्तयते चार्थं तं तं प्राप्नोति पूरुषः ब्रह्मोदीरितमेतद्धि तवाग्रे कथितं महत् इत्येवमुक्त्वा वचनं महर्षिस्तूष्णीं बभूवेन्दुमुखीं निरीक्ष्य संहृष्टचित्तापि तदा तदीया पादौ ननामातिमुदा स्वभर्तुः इत्यगस्त्यसारसंहितायाम् 11मुखी हनुमत्कवचं श्रीहनुमतार्पणमस्तु। ॐ श्रीहनुमते नमः।